महालक्ष्मीः परा देवता श्रीमहालक्ष्मी प्रसादद्वारा सर्वेष्टार्थसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। पद्मनाभप्रियाम् देवीम् पद्माक्षीम् पद्मवासिनीम् पद्मवक्त्राम् पद्महस्ताम् वन्दे पद्मामहर्निशम्। पूर्णेन्दुवदनाम् दिव्यरत्नाभरणभूषिताम् वरदाभयहस्ताढ्याम् ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपाम् भगवतः सच्चिदानन्दरूपिणीम् सर्वज्ञाम् सर्वजननीम् विष्णुवक्षस्थलालयाम् दयालुमनिशम् ध्यायेत् सुखसिद्धिस्वरूपिणीम्। अथ स्तोत्रम्। ॐ नित्यागतानन्तनित्यानन्दिनी जनरञ्जनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमाशक्तिर्मातृका बीजरूपिणी नित्यानन्दा नित्यबोधानादिनी जनमोदिनी सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रिः कालरात्रिस्त्रिलोचना।